शक्त्यायुक्ता यदि भवति शक्त प्रभवितुम् न चेदेवं देवो न खलु कुशल स्पन्दितुमपि अतस्त्वामाराध्यां हरिहर विरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृत पुण्य प्रभवति तनीयां संपांसुं तव चरण पंकेरुह भवं विरिञ्चि संचिन्वन् विरचयति लोकान विकलं वहत्येनं शौरिक कथमपि सहस्रेण शिरसा हरसं क्षुद्यैनं भजति भसितो धूलन विधिं अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंश्रामुररिपुवराहस्य भवति त्वदन्यपाणिभ्यामभयवरदो दैवतगणः त्वमेकानैवासि प्रकटितवराभीत्यभिनय भयात्रातुं दातुं फलमपि च वाञ्छा समधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननी पुरा नारी भूत्वा पुररिपुमपेक्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेखेन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम् धनुःपौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायोधनरथः तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपा अपाङ्गते लब्ध्वा जगदितमनङ्गो विजयते क्वणत्काञ्चीदामा करिकलभकुम्भस्तननत परीक्षीणा मध्ये परिणत शरश्चन्द्रवदना धनुर्बाणान् पाशं श्रणिमपि दधानाकरतलैः पुरस्तादास्ताम्नः पुरमथितो राहो पुरुषिक सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलया
भजन्ति त्वां धन्या कतिचन चिदानन्दलहरी महीं मूलाधारे कमपि मणिपूरे हुतवहम् स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोपि भ्रूमध्ये सकलमपि भित्त्वा कुलपतम् सहस्रारे पद्मे सहरहसि पत्या विहरसि सुधाधारा सारैश्चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमध्युष्टमलयम् स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी कवीन्द्राणां चेतः कमलवन बालात् परुच
भजन्ते ये संत कतिचिदरुणामेव भवति विरिञ्चि प्रेयस्यास्तरुणतर शृङ्गार लहरी गभीराभिर्वाभिर्विदध्यति सतां रञ्जनममी सवित्रीभिर्वाचं शशिमणिशिलाभङ्गरुचिभिः वशिन्याध्याभिस्त्वां सह जननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमला मोदमधुरैः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वामुर्वी मरुणिमणिमग्नां स्मरति यः भवन्त्यस्यत्रस्य द्वनहरिणशालीननयनाः सहोर्वश्यावश्य कति कति न गेर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो राधं ध्यायेद्यो हरमहिषिते मन्मथकला सद्य संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रवेन्दुस्तनयुगम् किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ष्ट्रान् दृष्ट्या सुखयति सुधाधारशिरया तटिल्लेखा तन्वीं तपन शशि वैश्वानरमयी निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां हृदि कमलमायेन मनसा महान्तः पश्यन्तो दधति परमाह्लादलहरी भवानि त्वं दासे मयि वितर धृष्टिं सकरुणा इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवी मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपद त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीराधं शम्भोरपरमपि शङ्के हृतमभूत्
यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनम् कुचाभ्यामानं रं कुटिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवति रुद्रक्षपयते तिरस्कुर्वन्नेतत्स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णादि च शिवः तवाज्ञामालं यक्षणचलितयोर्भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ह्येते शश्वन्मुकुलितकरोतं समकुटः विरिञ्चि पञ्चत्वं व्रजति हरिराप्नोति विरतिम् विनाशं कीनाशो भजति धनदो याति निधनम् वितन्द्री महेन्द्री विततिरपि सम्मीलितदृश महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिप्रादक्षिण्यक्रमणमशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृश सपर्यापर्यायस्तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणी विपद्यन्ते विश्वे विधिशतमखाद्यादिविशदः करालं यक्ष्वेलं कमलितवतः कालकलना न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहर पुरकैटभविदः कठोरे कोटीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोतिर्विजयते स्वदेहोद्भूताभिर्घृणिभिरणिमाद्याभिरभितो निषेव्ये नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयन समृद्धिं तृणयतो महासंवर्ताग्निर्विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रे सकलमतिसन्धाय भुवनम्
स्थितस्तत्तत्सिद्धि प्रसव परतन्त्रे पशुपतिः पुनस्त्वन्निर्बन्धादखिल पुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदम् शिवशक्तिः कामक्षितिरथरविशीतकिरणः स्मरोऽहं सश्चक्रस्तदनु च परामारहरयः अमीघ्रुल्लेखाभिस्तिसृभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवता स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवानौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषीत्ययमुभयसाधारणतया स्थितसम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायां न हि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुष चिदानन्दाकारं शिवयुवतिभावेन बिभृषे तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरम् परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनाम विषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकम् शिवं सेवे देवीमपि शिवसमानव्यवसिता ययोकान्त्या यात्या शशिकिरणसारूप्यसरणेः विधूतान्तर्ध्वान्ता विलसति च कोरीव जगति समुन्मीलत्संवित् कमलमकरन्दैकरसिकम् भजेऽहं सद्वन्द्वं किमपि महता मानसचरम् यदालापादष्टादशगुणितविद्या परिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यपयैव त
तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतम् तमीडे संवर्तम् जननि महतीं तांच समयान् यदा लोके लोकान् दहति महति क्रोधकलिते दयाद्राया धृष्टिशिशिरमुपचारं रचयति तटित्वन्तं शक्त्यातिमिरपरिपन्थि स्फुरणया स्फुरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषम् तव श्यामं मेघं कमपि मणिपूरैकशरणम् निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम् तवाधारे मूले सहसमयया लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे जनकजननि मज्जगद्दिदम् गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितम् किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छायाश्चूर्णशबलं चन्द्रशकलम् धनुशौनासीरं किमिति न निबध्नाति धिषणा धुनोतु ध्वान्तं न स्फुलितगलितेन्दीवरवनम् घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये वलमथन वाटि विटपिना तनोतु क्षेमं नस्तव वदन सौन्दर्यलहरी परिवाह स्रोतः सरणिरिव सीमन्त सरणिः वहन्ति सिन्दूरं प्रबलकमरि भारतिमिर द्विषां वृन्दैर्बन्दे कृतमिव नवेनार्ककिरणम् परालै स्वाभाव्यादलिकलभसश्रीभिरलकैः परीतं ते वक्त्रं परिहसति पङ्केरुहरुचिम् दरस्मेरे यस्मिन् दशनरुचि किञ्जल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहन चक्षुर्मधुलिहः ललाटं लावण्यद्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये
कुटघटितं चंद्रशकलं विपर्यासन्यासादुभयमपि संभूय च मिथः सुधालेपस्योथिः परिणमतिराकाहिमकरः भ्रवौ भुग्ने किञ्चित् भुवन भयभङ्गं व्यसनिने त्वदीये नेत्राभ्याम् मधुकर रुचिभ्याम् धृतगुणम् धनुर्मन्ये सव्ये तरकर गृहीतम् रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अह सूते सव्यं तव नयनमर्कात्मकतया त्रिया मां वामं ते सृजति रजनी नायकतया तृतीया ते दृष्टिर्दरदलित हे मां भुजरुचिः समाधत् ते सन्ध्यां दिवश निशयोरन्तरचरी विशाला कल्याणी स्फुट रुचिरयोध्या कुवलयैः कृपाधाराधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगर विस्तार विजया ध्रुवं तत्तन्नाम व्यवहरण योग्या विजयते कवीनां सन्दर्भस्तबकमकरन्दैकरसिकम् कटाक्षं व्याक्षेपभ्रमरकलभं कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गादलिकनयनं किञ्चिदरुणम् सरोष गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भीत सरसिरुह सौभाग्यजननी सखीषु स्मेराते मयि जननि दृष्टे सकरुणा गते कर्णाभ्यर्णं गरुत इव पक्ष्माणि दधति पुरां हेतुश्चित्त प्रशमरस विद्रावणफले इमे नेत्रे गोत्राधरपति कुलोत्तम सकलिके स्मर शर विलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्रत्रतयमिदमीशानदयिते पुनः स्रष्टुं देवान् द्रुहिण हरिरुद्रानुपरतान् रजस त्वं भिप्रत्तम इति गुणानां त्रयमिव
पित्री कर्तुं नः पशुपति पराधीन हृदये दया मित्रे नेत्रे वरुण धवल श्याम रुचिभिः न दशोणो गंगा तपन तनयेति ध्रुवममुं त्रयाणां तीर्थानामुपनयसि संभेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति वेद्याहुः सन्तो धरणिधर राजन्यतनये त्वदुन्मेष जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिभृतनिमेषास्तव दृशः पर्णे कर्णे जपनयन पैशून्यचकिता निलीयन्ते तो ये नियतमनिमेषाश्चफरिकाः इयञ्च श्रीर्बद्धच्छतपुटकवाटं कुवलयम् जहाति प्रत्युषे निशि च विघटय प्रविशति दृशाद्राघीयस्यादरदलितनीलोत्पलरुचा दवीयां सन्दीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता मने वा हर्म्ये वा समकरनि पातो हि मकरः अराळं ते पाळीयुगळमगराजन्यतनये न केशामाधत् ते कुसुमशरकोदण्डकुतुकम् शिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो दिशति शरसन्धानधिषणा स्फुरद्गण्डाभोग प्रतिफलितताटङ्कयुगळम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम् यमारुह्य दृह्यत्यवनिरथमर्केन्दुचरणम् महावीरो प्रमथ पतये सज्जितवते सरस्वत्या सूक्तिरमृतलहरी कौशलहरीः पिबन्त्या सर्वाणि श्रवणचुणुकाभ्यामविरलम् चमत्कारश्लाघा चलितशिरस कुण्डलगणो झणर्कारैस्तारै प्रतिवचनमाचष्ट इव ते श्रध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ता शिशिरकरणे श्वासगलितम्
स्वायत्ता संभरिरपि समुक्ता मणिधरः प्रकृत्या रक्तायास्तवसुदति दन्तच्छदरुचेः प्रवक्ष्ये सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्ब प्रतिफल नरागदरुणितं तुला मध्यारोढं कथमिव विलजेत कलया ज्योत्स्नाजालं तव वदनचन्द्रस्य पिबता चकोराणामासीदतिरसतया चञ्जुजडिमा अतस्ते शीतांशोरमृतलहरी स्वच्छन्दं निशि निशि भृशं काञ्जिकधिया अविश्रान्तं पत्युर्गुणगणकथाम्रेडन जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनाया स्फटिकधृषद च विमयी सरस्वत्या मूर्तिपरिणमति माणिक्य वपुष रणे जित्वा दैत्यानपहृतशिरस्त्रैः कवचिभिः निवृत्तैश्चण्डां शत्रुपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरसकला विलीयन्ते मातस्तव वदन ताम्बूलकबलाः विपञ्च्या गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने तदीयैर्माधुर्यैरपलपिततन्त्री कलरव चुळयति चोळेन निभृतम् कराग्रेण स्पृष्टं तुहिन गिरिणा वत्सलतया गिरीशेनोदस्तं मुहुरधरपानाकुलतया करग्राह्यं शम्भोर्मुखमुकुरवृन्तं गिरिसुते कथङ्कारं ब्रूमस्तव चुबुकमौपम्यरहितम् भुजाश्लेषान् नित्यं पुरदमयिथुक्कण्टकवती तव ग्रीवाधत् ते मुखकमलनाळश्रियमियम् स्वतश्वेता काला गरुबहुलजम्बालमलिना प्रणालीलालित्यं वहति यदधोहारलतिक गले रेखास्तिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानद्ध प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुरराजा
सीमानैवत् मृणाली मृद्वीनां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिजभवस्तौतिवदनैः नखेभ्यः संत्रस्यन् प्रथममथनादन्धकरिपोः चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया कथय कथयामः कथमुमे कयाचिद्वा साम्यं भजतु कलया हन्तकमलम् यदि क्रीडल्लक्ष्मीचरणतललाक्षारसचणम् समं देवी स्कन्दद्विपवदन स्तनयुगम् तवेदं नः खेदं हरतु सततं प्रश्नुतमुखम् यदा लोक्या शङ्का कुलितहृदयोः स जनकः स्वकुम्भौ हेरम्ब परिमृशति हस्तेन झटिति अमूते वक्षो जावमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो न गपतिपताके मनसि नः पिबन्तौ तौ यस्मादविदितमधू सङ्गरसिकौ कुमारावद्यापि द्विरदवदन क्रौञ्जदळनौ वहत्यम्बस्तं मे रमदनुजकुम्भ प्रकृतिभिः समारब्धा मुक्ता मणिभिरमलां हारलतिका कुचा भोगो बिम्बाधर रुचिभिरन्तःसमलिता प्रतापव्यामेश्रां पुरदमयिथु कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधर कन्ये हृदयतः पयपारावार परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानामजनिकमनीयः कवयित हर क्रोध ज्वालावलिभिरवलीढेन वपुष गभीरे तेनाभि सरसि कृतसङ्गो मनसि जग समुत्तस्थौ तस्मादचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति यदेतत्कालिन्दी तनुतरतरङ्गाकृति शिवे कृषे मध्ये किञ्चिद्
जननि तव यद्भाति सुधिया विमर्दादन्योन्यं कुचकलशयोरन्तरगतम् तनुभूतं व्योम प्रविशदिवनाभिं कुहरिणी स्थिरो गङ्गावर्तस्तन मुकुल रोमावळिलता कलावालं कुण्डं कुसुम शरतेजोहुत भुजः रते लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेर्गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो मन्मूर्तेर्नारीतिलकशनकैस्तृट्यत इव चिरं ते मध्यस्य त्रुटिततटिनीतीरतरुणा समावस्थास्थेनो भवतु कुशलं क्षीणतनये कुचौ सद्य स्विद्य तट घटित कूर्पास भितुरौ कशन्तौ दोर्मूले कनक कलशाभौ कलयता तवत्रातुं भङ्गादलमिति वलग्रं तनुभुवा त्रिधानद्धं देवी त्रिवळि लवलि वल्लिभिरिव गुरुत्वं विस्तारं क्षितिधरपति पार्वति निजात् नितम्बादाच्छिद्य त्वयि हरणरूपेण निदधे हतस्ते विस्तीर्णो गुरुरयमशेषवसुमती नितम्ब प्राग्भारस्थगयति लघुत्वं नयति च करीन्द्राणां शृङ्गान् कनककदली काण्डपटली उभाभ्यामूरुभ्यामुभयमपि निर्जित्य भवति सुवृत्ताभ्यां पत्युः प्रणति कठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकरि कुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्घेते विषमविशिखो बाढमकृत यदग्रे दृश्यन्ते दशशरफला पादयुगली दखाग्रच्छद्मानसुरमकुटशणैकनिशितः श्रुतीनां मूर्धानो दधति तव यौ शेखरतया ममाप्येतौ मातः शिरसि दयया देहि चरणौ ययोपाद्यं पातः पशुपतिजटाजूटतटिनी ययोर्लाक्षा
चूडामणि रुचिः नमो वाकं ब्रूमो नयन रमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुट रुचिरसालक्तकवते असूयत्यत्यन्तं यदभिहननाय स्पृहयते पशूनामेशान प्रमदवनकं केळितरवे मृषा कृत्वा गोत्रस्खलनमथ वैलक्ष्यनमितम् ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तः शल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितमेषा नरिपुणा हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणां निशिचरमभागे च विशदौ वरं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिना सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किम् पदं ते कीर्तीनां प्रपदमपदं देवि विपदा कथं नीतं सद्भिः कठिनकमठीकर्परतुला कथं वा बाहुभ्यामुपयमनकाले पुरभिदा यदा दायन्यस्तं दृशदिदयमानेन मनसा नखैर्नाकस्त्रीणां करकमलसङ्कोचशशिभिः तरूणां दिव्यानां हसत इव ते चण्डिचरणौ फलानि स्वस्थेभ्यः किसलयकराग्रेण ददता दरिद्रेभ्यो भद्रां श्रियमनिशमग्नाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशी अमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन्मन्दारस्तबकशुभगेया तु चरणे जन्मजीवकरणचरणश चरणता अतस्तेषां शिक्षां सुभगमणिमञ्जीरणितः चलादचक्षाणं चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिण हरिरुद्रेश्वर भ्रा
स्वच्छाया घटित कपट प्रच्छद पटः त्वदीयानां भासां प्रतिफलन रागारुणतया शरीरे शृङ्गारो रसैव दृशां दोग्धि कुतुकम् केशेषु प्रकृति सरला मन्दहसिते शिरीशाभा चित्ते दृशदुपलशोभा कुचतटे भृशं तन्वी मध्ये पृथुरुरसि जारोह विषये जगत्रातुं शम्भोर्जयति करुणा काचिदरुणा कलङ्क कस्तूरी रजनिकरबिम्बं जलमयम् कलाभिः कर्पूरैर्मरकतकरण्डं निबिडितम् तस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् विधिर्भूयो भूयो निविडयति नूनं तव कृते पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः पर्यामर्यादा तरलकरणानाम सुलभा तथा हेते नीत शतमखमुख सिद्धिमतुला तव द्वारोपान्तस्थितिभिरणिमाद्याभिरमराः त्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सती नाम चरमे कुरवकतरोरप्यसुलभः गिरामाहुर्देवीं द्रुहिण गृहिणीमागमविदो हरेः पत्नीं पद्मां हरसहचरीमद्रितनया तुरीया कापि त्वं दुरधिगमनिस्सीम महिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी कदा काले मातः कथय कलितालक्तकरसम् पिबेयं विद्यार्थी तव चरणनिर्णेजनजलम् प्रकृत्या मूकानामपि च कविता कारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसता स्वत्या लक्ष्म्या विधिहरि सपत्नो विहरते रते पातिं व्रत्यं शिथिलयति रम्येण वपुष चिरं जीवन्येव क्षपित पशुपाशं व्यतिकरः परा
संशयति रसं त्वद्भजनमूले प्रदीपज्वालाभिर्दिवसकरनीराजन विधिः सुधासूतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसमुहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम्